श्रीगणेशाय नमः। अथ श्री सरस्वती स्तोत्रम्। रविरुद्रपितामह विष्णुनुतं हरिचन्दन कुङ्कुमपङ्कयुतं मुनिवृन्द गजेन्द्र समानयुतं तव नौमि सरस्वती पादयुगं। शशिशुद्धसुधाहिम धामयुतं शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभावितभिन्नपदं प्रभुचित्तसमाहित साधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमञ्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीन जनाश्रय पारमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथ धामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिद्युति शुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोमितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थितिभीतिपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। इदं स्तवं महापुण्यं ब्रह्मणा च प्रकीर्तितं यः पठेत् प्रातरुत्थाय तस्य कण्ठे सरस्वती। श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना। श्वेताक्षी शुक्लवस्त्रा च श्वेतचन्दनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा। स्तोत्रेणानेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वा विद्यां लभन्ति ते। या देवी स्तूयते नित्यं ब्रह्मोन्द्रसुरकिन्नरः सा ममैवास्तु जिह्वाग्रे पद्महस्ता सरस्वती। रविरुद्रपितामह विष्णुनुतं हरिचन्दन कुङ्कुमपङ्कयुतं मुनिवृन्द गजेन्द्र समानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिम धामयुतं। शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषित भूतिभवं भवभावविभावित भिन्नपदं प्रभुचित्तसमाहित साधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमञ्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीन जनाश्रय पारमिदं सकलागम भाषित भिन्नपदं परिपूरित विश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्ण मनोरथ धामनिधिं परमार्थ विचार विवेक विधिं सुरयोषित सेवित पादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिद्युति शुभ्रकरं विषयादि महाभय वर्णहरं निजकान्ति विलोमित चन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थिति भीतिपदं गुणगौरवगर्वित सत्यपदं कमलोदरकोमल पादतलं तव नौमि सरस्वती पादयुगम्। इदं स्तवं महापुण्यं ब्रह्मणा च प्रकीर्तितं यः पठेत् प्रातरुत्थाय तस्य कण्ठे सरस्वती। श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना। श्वेताक्षी शुक्लवस्त्रा च श्वेतचन्दनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा। स्तोत्रेणानेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वा विद्यां लभन्ति ते। या देवी स्तूयते नित्यं ब्रह्मोन्द्रसुरकिन्नरः सा ममैवास्तु जिह्वाग्रे पद्महस्ता सरस्वती। रविरुद्रपितामह विष्णुनुतं हरिचन्दन कुङ्कुमपङ्कयुतं मुनिवृन्द गजेन्द्र समानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिम धामयुतं शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषित भूतिभवं भवभावविभावित भिन्नपदं प्रभुचित्तसमाहित साधुपदं। तव नौमि सरस्वती पादयुगम्। भवसागर मञ्जन भीतिनुतं प्रतिपादित सन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीन जनाश्रय पारमिदं सकलागम भाषित भिन्न पदं परिपूरित विश्वमनेक भवं तव नौमि सरस्वती पादयुगम्। परिपूर्ण मनोरथ धामनिधिं परमार्थ विचार विवेक विधिं सुरयोषित सेवित पादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिद्युते शुभ्रकरं विषयादि महाभय वर्णहरं निजकान्ति विलोमित चन्द्र शिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थिति भीतिपदं गुणगौरव गर्वित सत्यपदं कमलोदर कोमल पादतलं तव नौमि सरस्वती पादयुगम्। इदं स्तवं महापुण्यं ब्रह्मणा च प्रकीर्तितं यः पठेत् प्रातरुत्थाय तस्य कण्ठे सरस्वती। श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतचन्दनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा। स्तोत्रेणानेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वा विद्यां लभन्ति ते। या देवी स्तूयते नित्यं ब्रह्मोन्द्रसुरकिन्नरः सा ममैवास्तु जिह्वाग्रे पद्महस्ता सरस्वती। रविरुद्रपितामह विष्णुनुतं हरिचन्दन कुङ्कुमपङ्कयुतं मुनिवृन्द गजेन्द्र समानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिम धामयुतं शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषित भूतिभवं भवभावविभावित भिन्नपदं प्रभुचित्तसमाहित साधुपदं तव नौमि सरस्वती पादयुगम्। भवसागर मञ्जन भीतिनुतं प्रतिपादित सन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीन जनाश्रय पारमिदं सकलागम भाषित भिन्न। परिपूरितविश्वमनेकभवं तव नौमि सरस्वति पादयुगम्। परिपूर्णमनोरथ धामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वति पादयुगम्। सुरमौलिमणिद्युति शुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोमितचन्द्रशिवं तव नौमि सरस्वति पादयुगम्। गुणनैककुलं स्थितिभीतिपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वति पादयुगम्। इदं स्तवं महापुण्यं ब्रह्मणा च प्रकीर्तितं यः पठेत् प्रातरुत्थाय तस्य कण्ठे सरस्वती। श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना। श्वेताक्षी शुक्लवस्त्रा च श्वेतचन्दनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा। स्तोत्रेणानेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वा विद्यां लभन्ति ते। या देवी स्तूयते नित्यं ब्रह्मोन्द्रसुरकिन्नरः सा ममैवास्तु जिह्वाग्रे पद्महस्ता सरस्वती। रविरुद्रपितामह विष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभावितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमञ्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीन जनाश्रय पारमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथ धामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिद्युते शुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोमितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थिति भीतिपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। इदं स्तवं महापुण्यं ब्रह्मणा च प्रकीर्तितं यः पठेत् प्रातरुत्थाय तस्य कण्ठे सरस्वती। श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना श्वेताक्षी शुक्लवस्त्रा च श्वेतचन्दनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा। स्तोत्रेणानेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वा विद्यां लभन्ति ते। या देवी स्तूयते नित्यं ब्रह्मोन्द्रसुरकिन्नरः सा ममैवास्तु जिह्वाग्रे पद्महस्ता सरस्वती। रविरुद्रपितामह विष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषित भूतिभवं भवभावविभावित भिन्नपदं प्रभुचित्तसमाहित साधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमञ्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीन जनाश्रय पारमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथ धामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिद्युते शुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोमितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थिति भीतिपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। इदं स्तवं महापुण्यं ब्रह्मणा च प्रकीर्तितं, यः पठेत् प्रातरुत्थाय तस्य कण्ठे सरस्वती। श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता, श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना। श्वेताक्षी शुक्लवस्त्रा च श्वेतचन्दनचर्चिता, वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा। स्तोत्रेणानेन तां देवीं जगद्धात्रीं सरस्वतीं, ये स्मरन्ति त्रिकालेषु सर्वा विद्यां लभन्ति ते। या देवी स्तूयते नित्यं ब्रह्मोन्द्रसुरकिन्नरः, सा ममैवास्तु जिह्वाग्रे पद्महस्ता सरस्वती। रविरुद्रपितामह विष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं, मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बरबिम्बसमानकरं, बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषित भूतिभवं भवभावविभावित भिन्नपदं, प्रभुचित्तसमाहित साधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमञ्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं, विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीन जनाश्रय पारमिदं सकलागमभाषितभिन्नपदं, परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथ धामनिधिं परमार्थविचारविवेकविधिं, सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिद्युति शुभ्रकरं विषयादिमहाभयवर्णहरं, निजकान्तिविलोमितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थिति भीतिपदं गुणगौरवगर्वितसत्यपदं, कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। इदं स्तवं महापुण्यं ब्रह्मणा च प्रकीर्तितं, यः पठेत् प्रातरुत्थाय तस्य कण्ठे सरस्वती। श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता, श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना। श्वेताक्षी शुक्लवस्त्रा च श्वेतचन्दनचर्चिता, वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा। स्तोत्रेणानेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वा विद्यां लभन्ति ते। या देवी स्तूयते नित्यं ब्रह्मोन्द्रसुरकिन्नरः सा ममैवास्तु जिह्वाग्रे पद्महस्ता सरस्वती। रविरुद्रपितामह विष्णुनुतं हरिचन्दन कुङ्कुमपङ्कयुतं मुनिवृन्द गजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगं। शशिशुद्धसुधाहिम धामयुतं शरदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषित भूतिभवं भवभावविभावित भिन्नपदं प्रभुचित्तसमाहित साधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमञ्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीन जनाश्रय पारमिदं सकलागम भाषित भिन्नपदं परिपूरित विश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथ धामनिधिं परमार्थ विचार विवेक विधिं सुरयोषित सेवित पादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिद्युति शुभ्रकरं विषयादि महाभय वर्णहरं निजकान्ति विलोमित चन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थिति भीतिपदं गुणगौरवगर्वित सत्यपदं कमलोदरकोमल पादतलं तव नौमि सरस्वती पादयुगम्। इदं स्तवं महापुण्यं ब्रह्मणा च प्रकीर्तितं यः पठेत् प्रातरुत्थाय तस्य कण्ठे सरस्वती। श्वेतपद्मासना देवी श्वेतपुष्पोपशोभिता श्वेताम्बरधरा नित्या श्वेतगन्धानुलेपना। श्वेताक्षी शुक्लवस्त्रा च श्वेतचन्दनचर्चिता वरदा सिद्धगन्धर्वैर् ऋषिभिः स्तूयते सदा। स्तोत्रेणानेन तां देवीं जगद्धात्रीं सरस्वतीं ये स्मरन्ति त्रिकालेषु सर्वा विद्यां लभन्ति ते। या देवी स्तूयते नित्यं ब्रह्मोन्द्रसुरकिन्नरः सा ममैवास्तु जिह्वाग्रे पद्महस्ता सरस्वती।